अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम्। एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ स्वात्मानं घोषितवान्। प्रधानमन्त्री नरेन्द्रमोदिनः प्रशंसकत्वेन नवदिल्ल्याम् आयोजितस्य संयुक्तराज्य अमेरिकादेशस्य 50-200तमवर्षपरं स्वतन्त्रता दिवस समारोहं दूरभाषमाध्यमेन असौ सम्बोधितवान्। तेन उक्तं भारतं मयि कर्तुमर्हति प्रतिशतं शतमितं विश्वासम् इति। राष्ट्रपतिः द्रौपदी मुर्मुवर्या अद्य प्रदद्यात् पद्मपुरस्कारान्। स्वक्षेत्रे उत्कृष्टकार्याणि साधितवद्भ्यः प्रदीयेत सम्माननम्। द्वादशकक्षायाः उत्तरपुस्तिकानां प्रतिलिपिप्राप्त्यर्थमस्ति अद्य अन्तिमः दिनाङ्कः। केन्द्रीयमाध्यमिकशिक्षामण्डलेन छात्रेभ्यः आवेदनं विधातुं पर्याप्तसमयप्रदानस्य उद्देश्येन विहितः आसीत् निर्णयः एषः। देशस्य अधिकतरभागेषु भीषणनिदाघलहर्याः दुष्प्रभावितं जनजीवनम्। ऋतुविज्ञानविभागेन एतत् सप्ताहान्तं यावत् एवमेव आतपाधिक्यम् अनुभूयेत इत्येवं विहितमस्ति अनुमानम्। अथ 23 अधोवर्षदेशीयान् आलक्ष्य आयोज्यमानायाम् एशिया महाद्वीपीय मल्लयुद्धप्रतियोगितायां भारतस्य भद्रतरं प्रदर्शनम्। तावद्द्वितीयदिवसे स्वर्णपदकत्रयं समेत्य समर्जितानि भारतेन 8 पदकानि। साम्प्रतं वार्ताः विस्तृतीकृताः। संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ स्वात्मानं प्रधानमन्त्रिणः नरेन्द्रमोदिनः प्रशंसकत्वेन घोषितवान्। असौ नवदिल्ल्याम् आयोजितं संयुक्तराज्यामेरिकादेशस्य 50-200तमवर्षपरं स्वतन्त्रता दिवस समारोहं दूरभाषमाध्यमेन सम्बोधितवान्। तेन उक्तं भारतं मयि कर्तुमर्हति प्रतिशतं शतमितं विश्वासम् इति। विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य अथ संयुक्तराज्य अमेरिकादेशस्य मार्को रूबियो इत्येतस्य च मध्ये नवदिल्ल्यां हैदराबाद हाउस इत्यत्र द्विपक्षस्तरीयः संवादः ह्यः अनुष्ठितः अभवत्। तत्र तयोः मध्ये ऊर्जा वाणिज्य निवेश विशिष्ट प्रविध्यादि विभिन्न प्रकरणेषु महती चर्चा जाता। एतस्मिन् संवादे ऊर्जा वाणिज्य निवेश प्रमुख प्रविधि क्षेत्राणि अथ देशद्वय नागरिकान् च अवलम्ब्य पारस्परिक सम्बन्धानां संवर्धनाय उपायाः चर्चिताः अभवन्। उभौ अपि नेतारौ क्षेत्रीय वैश्विक शान्ति सुरक्षा विषयान् अथ पश्चिमेशिया संकटं तस्य च आर्थिक दुष्प्रभावं विशेषतः ऊर्जापूर्तिप्रभावम् अपि आलक्ष्य गहनतया विमर्शं विहितवन्तौ। अवधेयमस्ति यत् संयुक्तराज्य अमेरिकीयः विदेशमन्त्री रूबियो इत्यसौ क्वाड इत्येतस्य विशेषसमूहस्य 4 देशानां विदेशमन्त्रिणां समुपवेशने प्रतिभागितां विधातुम् एतेषु दिवसेषु भारतम् आगतः अस्ति। 4 विदेशमन्त्रिणां समुपवेशनं वस्तुतः मे मासस्य 26 दिनाङ्के अर्थात् श्वः नियतम् अस्ति। समग्रतः विदेशमन्त्रिणः रूबियो इत्येतस्य हि यात्रायाः उद्देश्यं तु उभयोः देशयोः मध्ये सम्बन्धानां स्थिरीकरणमात्रम् अस्ति। राष्ट्रपतिभवने अद्य पद्मपुरस्कारप्रदानं जायेत। राष्ट्रपतिः द्रौपदी मुर्मुवर्या अद्य पद्मपुरस्कारान् प्रदद्यात्। ध्यातव्यमस्ति यत् विविधक्षेत्रेषु उत्कृष्टकार्यसम्पादकाः भारतप्रशासनेन पद्मपुरस्कारैः अलङ्क्रियन्ते इति। एतस्मिन् क्रमे संस्कृतक्षेत्रसम्बद्धः शतावधानी डॉक्टर रा गणेशः पद्मभूषणालङ्करणेन सभाजितः भवेत्। पद्मभूषणपुरस्कारावाप्तेः पूर्वं तेन काव्यगतलालित्यपुरस्सरं कृतज्ञताज्ञापकः स्वीयः भावः तावत् अभिव्यक्तः। पद्मसिंहासनासीनां भारतीं भावयन्नहं पदपद्मेऽर्पयामि यस्याः पद्मभूषणभूषणं तदिदं महत्प्रमोदस्थानं तथा राष्ट्रीयं गौरवं तावत् संस्कृतविदुषां तथा भारतीयसाहित्यपरम्परायाः अपि गौरवार्थं तत् सभाजनार्थं मत्परतः समर्पयामि। भारतीय कला, भारतीय संस्कृतिः
अनेन सभाजनेन पूजिता भवेत्, भूषिता भवेत् इत्याशासे जियात् संस्कृतं, जियात् भारतम्। द्वादशकक्षायाः उत्तरपुस्तिकानां प्रतिलिपिप्राप्त्यर्थम् अद्य अन्तिमः दिनाङ्कः अस्ति इति सर्वैः ज्ञातमेव। केन्द्रीयमाध्यमिकशिक्षामण्डलेन छात्रेभ्यः आवेदनं विधातुं तावत् पर्याप्तसमयप्रदानस्य उद्देश्येन एषः विशिष्टः निर्णयः विहितः आसीत्। कोलकातानगर्याम् आर्जीकर इत्येतेन सम्बद्ध बलात्कारहत्या प्रकरणाभ्यां पश्चात् पश्चिमबङ्गालप्रशासनेन महनीयं कार्यान्वयनं समाचरितम्। तत्र राज्यप्रशासनेन निलम्बितं चिकित्सकम् अभीकडे इत्येतं विरुध्य विभागीयकार्याचरणम् आरब्धम्। आरोपिचिकित्सकं विरुध्य गम्भीरारोपाणां निरीक्षणं वस्तुतः समारब्धमस्ति। अवधेयमस्ति यदसौ चिकित्सकः गतवर्षे सेप्टेम्बर् मासिके 5 दिनाङ्के निलम्बितः अपि आसीत्। पश्चिमबङ्गालप्रशासनस्य अधिसूचनानुसारेण आरोपगाम्भीर्यं ध्यात्वा निर्णयः एषः गृहीतः अस्ति यत् तं चिकित्सकं विरुध्य विभागीयकार्याचरणम् आरब्धव्यम् इति। वस्तुतः 24-2000 ऑगस्ट मासे आर्जिकर मेडिकल कॉलेज एंड हॉस्पिटल इत्यस्मिन् महाविद्यालय चिकित्सालय परिसरे कार्यं विदधतीं चिकित्सकाम् आलक्ष्य जाताभ्यां बलात्कार हत्या प्रकरणाभ्यां पश्चात् डॉक्टर अभीगडे इत्यसौ साम्प्रतं गहन निरीक्षणक्रमे आयातः इति विशेषः। पश्चिमबङ्गालराज्ये प्रशासनपरिवर्तनेन सहैव अनेक महत्वपूर्णनिर्णयाः ख्यापिताः जाताः। पश्चिमबङ्गालराज्यस्य मुख्यमन्त्री शुभेन्दुः अधिकारी पूर्ववर्तिनः ममताप्रशासनस्य बकरीद इत्येतद्दिनम् अभिलक्ष्य अवकाशविषयकं निर्णयम् अपि परिवर्तितवान्। वस्तुतः गतप्रशासने बकरीद इत्येतदर्थं दिनद्वयस्य अवकाशः प्रदीयते स्म, किन्तु अधुना एतद्वर्षे मे मासिकस्य 28तमे दिनाङ्के आयोक्ष्यमाणे ईद उल अजहा इत्यस्मिन् पर्वणि केवलस्य एकदिवसस्य एव अवकाशः प्रदत्तः भवेत्। एतस्य अर्थः यद् अवकाशः मे मासिके 28तमं दिनाङ्कमुद्दिश्य एव साम्प्रतं नियतः अस्ति इति। देशे सर्वत्र कठोर सुरक्षा पुरस्सरं सिविल सर्विसेज इत्येतस्याः प्रथितपरीक्षायाः प्रारम्भिकक्रमस्य आयोजनं ह्यः अभवत्। प्रारम्भिकक्रमस्य परीक्षा एषा 2 सत्रयोः सम्पन्ना। प्रथमं सत्रं तावत् प्रातः 9:30 सार्धैकादशवादनं यावत्, अथ द्वितीयं सत्रम् अपराह्णे 2:30 सार्धचतुर्वादनं यावत् अनुष्ठितम् अभवत्। परीक्षायाः शुचितां निष्पक्षतां च सुनिश्चेतुं संघलोकसेवायोगेन सर्वेषु परीक्षाकेन्द्रेषु जैमर इत्येतानि सञ्चारपरतरङ्गरोधकानि यन्त्राणि प्रयुक्तानि आसन्। एतेन सहैव परीक्षार्थिप्रवेशः आयोगेन निर्गतप्रवेशपत्रेण मूलपरिज्ञानपत्रेण च सह समभवत्। परीक्षाकेन्द्रेषु दूरभाषयन्त्राणां स्यूतपुटकादीनाम् अथ वैद्युतोपकरणानां नयनमपि सर्वथा निषिद्धमासीत्। परीक्षाकक्षे पार्श्वनित्राणादीनां धारणं विधाय प्रवेशः अपि सर्वथा निषिद्धः एव आसीत्। परीक्षार्थिभिः केवलं पारदर्शिजलपात्रमेव स्वीकर्तुं शक्यते स्म। शुचिताहेतुः परीक्षायाः अनन्तरं सत्वरमेव अस्थायिनी उत्तरकुञ्जी अपि प्रकाशिता भवेत्। अनतिचिरमेव षोडशे असम विधानसभायाः अधिवेशने नवनिर्वाचितविधायकेषु कश्चन विशेषव्यवहारः दृष्टिपथमायातः। वस्तुतः एतेषु विधायकेषु 17 संख्याकाः संस्कृतभाषया शपथग्रहणम् अकुर्वन् इति नूनम् अत्यन्तं विशिष्टं तथ्यम्। इतः पूर्वं पश्चिमबङ्गालराज्ये अपि केचन विधायकाः संस्कृतभाषया एव शपथग्रहणम् अकुर्वन् इति संस्कृतानुरागिभिः ज्ञातमेव। वस्तुतः संस्कृतभाषया एवं असमराज्यस्य 17 विधायकैः विहितं शपथग्रहणं राजनीतिकक्षेत्रं समेत्य सामाजिकक्षेत्रमपि सत्प्रेरयेत् इति नूनं वक्तुं शक्यम्। वस्तुतः भारतीयां परम्परां भाषां च प्रति श्रद्धा सम्मानादिभावभरितैः एतैः विधायकैः संस्कृतभाषायाः राजनीतिपटले अपि चयनम् एतस्याः भाषायाः पुनरुत्थानप्रचारपरक्षेत्रार्थं विशेषसङ्केतं प्रयच्छति। विशेषतः असमादिराज्येषु संस्कृतभाषामालक्ष्य एतादृशः पदक्षेपः जनान् संस्कृतं प्रति इतोपि सत्प्रेरयिष्यति इति विशेषज्ञैः उत्प्रेक्ष्यमाणम्। असमक्षेत्रे 16 विधानसभायाः शपथग्रहणसमये तत्र 17 संख्यकाः सम्मानिताः विधायकाः संस्कृतेन एव शपथवाक्यं पठितवन्तः। तेभ्यः सर्वेभ्यः संस्कृतभारती
उत्तरसमप्रान्ततः धन्यवादः कृतज्ञता च निवेद्यते। एतत् न केवलं संस्कृतस्य कृते एव शोभनम्, अपि तु अनेन संस्कृतभाषा व्यवहारेण तत्र विधानसभा इति नयक्षेत्रे अपि भारतीयपरम्परायाः अनुसरणं तत्र प्रयुक्तमस्ति। संस्कृतस्य प्रचारे प्रसारे च एतत् तत्र श्लाघासूचकं भविष्यति इति निश्चितं वक्तुं शक्यते। सर्बिया देशस्य राजधान्यां बेल्ग्रेड नगर्यां प्रशासन विरोधि प्रदर्शनेभ्यः पश्चात् हिंसा प्रवर्धिता अभवत्। तत्र विरोध प्रदर्शनकारिणाम् आरक्षिबलानां च मध्ये संघर्षः अभवत्। तदनन्तरम् आरक्षिबलैः अश्रुवायुप्रयोगः अपि विहितः। अपरतः केचन प्रदर्शनकारिणः आरक्षिबलं प्रति वस्तूनि प्रक्षिप्तवन्तः। अथ कूटकपात्राणि अग्निमयानि अपि विहितवन्तः। सर्बिया देशस्य छात्रनेतृत्वे विरोधान्दोलनं वस्तुतः निर्वाचनपरिष्कारादीनां याचनाः पुनः पुनः प्रकटयति इति अवधातव्यम्। माउंट एवरेस्ट इत्याख्ये जगतः उच्चतमपर्वतशिखरे आरोहणम् एकैकस्य हि पर्वतारोहिणः स्वप्नः भवति। परं स्वप्नः एषः येषां पर्वतारोहिणां वस्तुतः पूर्णतां याति ते तु अत्यल्पाः एव। तावत् नेपालदेशस्य विशिष्टः पर्वतारोही कामी रीता शेर्पा इत्यसौ नवम् ऐतिह्यं विरचय्य 32 एवरेस्ट इत्याख्ये जगतः उच्चतमपर्वतशिखरे आरोहणं विहितवान् इति अवधातव्यं तथ्यम्। देशस्य अधिकतरभागेषु भीषणनिदाघलहर्याः तावत् जनजीवनम् अत्यन्तं दुष्प्रभावितम् आलक्ष्यमाणमस्ति। ऋतुविज्ञानविभागेन एतत् सप्ताहान्तं यावत् एवमेव आतपाधिक्यं सततम् अनुभूयेत इत्येवं विधम् अनुमानं पूर्वतः सम्प्रकाशितमस्ति। क्रीडावार्तासु 23 अधो वर्षदेशीयान् आलक्ष्य आयोज्यमानायाम् एशिया महाद्वीपीय मल्लयुद्धप्रतियोगितायां भारतस्य भद्रतरं प्रदर्शनं जायमानमस्ति। तावत् भारतेन द्वितीये दिवसे ह्यः स्वर्णपदकत्रयं समेत्य आहत्य तावत् 8 पदकानि समर्जितानि सन्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।